ओ भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते प्रथम स्कंधे अथ त्रयोदशोऽध्यायः। श्रुत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाद्धास्तिनपुरं तया वाप्तविवेत्सितः यावतः कृतवान् प्रश्नान् छत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रा सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः सारद्वतः प्रथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर्ज्ञातयः सश्रुताः स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम् अभिसंगम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघं विरहौतकण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृतासन् परिग्रहं तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्। युधिष्ठिर उवाच अपि स्मरथ नो युष्मत्पक्षच्छायासमेधितान् विपद्गणाद्विषाज्ञान्यादेर्मूर्छिता यत् समातृका कयावृत्त्या वर्तितं वश्चरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानिह भूतले भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तः स्थेन गदाभृता अपि नः सुहृदस्तात् बान्धवाः कृष्णदेवताः द्रष्टाः श्रुता वा यद्वः स्वपुर्यां सुखमाश्रिते इत्युक्तो धर्मराजेन सर्वं तत् संवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दुर्विशेषेऽहं नृणां स्वयमुपस्थितं नन्वप्रियं दुर्विशेऽहं नृणां स्वयमुपस्थितं नावेदयत् सकरुणो दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डं यथावदघकारिषु यावद्दधार शूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया एवं ग्रहेषु शक्तानां प्रमत्तानां तदिहया अत्यक्रामद्विज्ञातः कालः परं दुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रं भाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रियानयस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येते
किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्रा हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तोर्जीवितासायया भवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरुदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तद्दत्तैर्षुभिः कियत् तस्यापि तौ देहोऽयं कृपणस्य जिजीविषोः परत्यनिच्छतो जीर्णो जरया वाशशीयो गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यः स्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोद्दीचीं दिशं यातु स्वैर्ज्ञातगतिर्भवान् इतोर्वाक्प्रायसः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा श्वेषु स्नेहपाशान्ध्रढिम्नो निश्चक्रां भ्रातृसन्दर्शिताद्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव शतसंप्रहारः अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान् नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं प्रपच्छोद्विग्नमानसः गावल्गणे क्व नस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा चाहत पुत्रार्ता पितृव्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुः सभार्यया आसं समानः समलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः पितृव्यो क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां वेष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे प्रभोः पादावनुस्मरन् संजय उवाच नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दनः गान्धार्याव महाबाहो मुसितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर्वाच नाहं वेदगतिं पित्रोर्भगवन् क्व गतावितः अम्बावाहत पुत्रार्ता क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथावभासे भगवान् नारदो मुनिसत्तमः
प्रियतमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपालायस्ये मे वहन्ति बलिमीशितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसि प्रोतास्तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशुतुः यथा क्रीडोपस्कराणां संयोगविगमाविः इच्छया क्रीडितुः स्यातां तथैवेशेच्छया नृणां यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयं सर्वथा नहि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यं ज्ञानकृतमात्मनः कथं त्वनाथाः कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपायेत सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानां पदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनं तदिदं भगवान् राजन् एक आत्मा आत्मनं स्वदृक् अन्तरो अनन्तरो भाति पश्यतं माययोरुधः सेयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्य यां भावाय सुरद्विषाम् निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयमेवेक्षध्वं भवेद् यावदिहेश्वरः धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः श्रुतोभिः सप्तभिर्या वै स्वर्धुनी सप्तधा व्यधात् सप्तानां प्रीतये नाना सप्तश्रोतः प्रचक्षते स्नात्वानुशवनं तस्मिन् हुत्वा चाग्निन्यथा विधि अबभक्ष उपशान्तात्मा स आस्ते विगतैषणः जितासनो जितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनया ध्वस्त रजः सत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्माण्ड्यात्मानमाधारे घटाम्बरमिवाम्बरे ध्वस्तमाया गुणोदर्को निरुद्धकर्णाशयः निवर्तिताखिलाहार आस्ते स्थाणुरिवाचलः तस्यान्तरायो मयि बाभूः सन्न्यस्ताखिलकर्मणः स वा अद्यतनाद् राजन् परतः पञ्चमेहनि कलेवरं हास्यति स्वं तच्च भस्मी दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे बहिः स्थितां पतिं साध्वीतमग्निमनुवेक्ष्यति विदुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्मात् गन्ता तीर्थनिषेवकः इत्युक्त्वाथारुहत् स्वर्गं नारदः सह तुम्बरुः युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषेयोपाख्याने त्रयोदशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ चतुर्थोऽध्यायः। सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णौ बन्धुदिद्रक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं व्यतीताः कतिचिन्मासास्तदा नायात्ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वेहः कालस्य च गतिं रौद्रां विपर्यस्ततुर्धर्मिणः पापीयसीं नृणां वार्तां क्रोधलोभानृतात्मनां जिह्मप्रायं व्यवहृतं साठ्यमिश्रं च सौहृदं पितृमातृसुहृदभ्रातृ दम्पतीनां च कल्कनं निमित्तान्यतरिष्टानि काले त्वनुगते नृणां लोभाद्यधर्मप्रकृतिं दृष्ट्वोवाचानुजं नृपः। युधिष्ठिर उवाच सम्प्रेषितो द्वारिकायां जिष्णुर्बन्धुदिद्रक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं गताः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतोर्नाहं वेदेदमञ्जसा अपि देवर्षिणादिष्टः सकालोऽयम् उपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवानुत्सिस्रक्षते यस्मान्नः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः आसन् सपत्नविजयो लोकाश्च यदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैहिकान् दारुणान् संसतो दूरात् भयं नो बुद्धिमोहनम् ऊर्वक्षिबाहवो मह्यं स्फुरन्त्यङ्ग पुनः पुनः बेपथुश्चापि हृदये आरादास्यन्ति विप्रियं शिवैष्योदन्तमादित्यम् अभिरौत्य न लानना मामङ्गसारमेयोऽयमर्भिरित्यभिरुवत् मामङ्गसारमेयोऽयम् अर्भिरेव इति अभिरुवत् सस्ताः कुर्वन्ति मां सभ्यं दक्षिणं पशवो परे बाह्यांश्च पुरुषव्याघ्र लक्षैरुदतो मम मृत्युदूतः कपोतोऽयम् उलूकः कम्पयन्मनः प्रत्युलूकश्च कुह्वानैर्निद्रौ शून्यमिच्छतः धूम्रः दिशः परिधयः कम्पते भूः सहाद्रिभिः निर्घातश्च महास्तात् साकं च स्तनित्युनिभिः वायुर्वाति खरस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा बीभत्समेव सर्वतः सूर्यं हतप्रभं पश्ये ग्रहमर्दं मिथो दिवि ससङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी नद्यो नदाश्च क्षुभिताः सरांसि च मनांसि च न ज्वलत्यग्निराज्येन कालोऽयं किं विधास्यते
न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्त्यश्रभाव्रजे दैवतानि रुदन्तीव स्विद्यन्ति ह्युच्चलन्ति च इमे जनपदा ग्रामाः पुरोद्यानाकराश्रमाः भ्रष्टश्रियो निरानन्दाः किं घं दर्शयन्ति नः मन्ये एतैर्महोत्पानैर्नूनं भगवतः पदैः अनन्यपुरुषश्रीभिर्हीनार् भूर्हत सौभगा इति चिन्तयतस्तस्य द्रष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद् ब्रह्मन् यदुर्पुर्याः कपिध्वजः तं पादयोर्निपतितं यथा पूर्वमातुरम् अधोवदनमबिन्दून् सृजन्तं नयनाब्जयोः विलोक्योद्विग्नहृदयो भिक्षाय मनुजं नृपः पृच्छति स्म सुहृन् मध्ये संस्मरन्नारदेरितं युधिष्ठिर उवाच कच्चिन्दानर्थपुर्यां नः स्वजनाः सुखमाशते मधुभोजदशार्हाः सात्वतान्धकवृष्णयः सूरो मातामहः कच्चित् स्वस्यास्ते वाथमारिषः मातुलः सानुजः कच्चित् कुशल्यानकदुन्दुभिः सप्तस्वसारस्तत्पत्न्यो मातुलान्याः सहात्मजाः आस्ते सश्नुषाः क्षेमं देवकी प्रमुखाः स्वयं कच्चित् राजाहुको जीवत्ये सत्पुत्रोऽस्य चानुजः हृदि कः सशुतो क्रूरो जयन्तगदशारणाः आस्ते कुशलं कच्चित् देश्च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् शाश्वतं प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो अनिरुद्धो वर्धते भगवानुत सुषेणश्चारुदेष्णश्च शाम्भोजाम्बवती सुतः अन्ये च कार्ष्णिप्रवराः सपुत्रार्षभादयः तथैवानुचराः सौरेः श्रुतदेवोद्भवादयः सुनन्दनन्दशीर्षण्या ये चान्ये सात्वतर्षभाः अपि स्वस्त्यास्ते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरेषु धर्मायां सुखमास्ते सुहृद्व्रतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधा वाद्योऽनन्तसखः पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यद्वोर्चिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादश्रुष्णुमुख्यकर्मणा सत्यादयो द्वयष्टसहस्रयोषितः निर्जित्य सङ्ख्ये त्रिदशास्तदाशिषो हरन्ति वज्रायुधबल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीरा ह्यकुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिराहृतां बलात् सभां सुधर्मां सुरसत्तमोचितां
कच्चित्तेनामयं तात भ्रष्टतेजा विभासि मे अलब्धमानो विज्ञातः किं वा तात चिरोषितः कच्चिनाभिहतो भावैः शब्दादिभिर्मङ्गलैः न दत्तमुक्तमर्थेभ्यः आशया यत् प्रतिश्रुतं कच्चित्त्वं ब्राह्मणं बालं गां वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्त्वं नात्याक्षी शरणप्रदः कच्चित्त्वं नागमो गम्यां वा सत्कृतं स्त्रियं पराजितो वाथ भवान्नोत्तम ऐर्णासमैः पथे अपि स्वित्पर्यभुङ्क्तास्त्वं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यदक्षमम् कच्चित् पृष्ठत मे नाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे तेऽन्यथा नरुक इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदं तुभ्यमेव समर्पितम्। सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। सब संतन की जय, सब भक्तन की जय। जय जय श्री सीताराम, जय जय श्री राधे। क्षमा प्रार्थना। कभी कभी बड़े बड़े पद हो जाते हैं कन्हैया जी, और हम उसको विच्छेद नहीं कर पाते हैं, उसमें गलतियां हो जाती हैं। तो जो भी गलतियां हो जाएं उसे क्षमा करें। राधे राधे कृष्ण राधे।